भवतां समेषां संस्कृत ईपीजी पाठशालायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणविभागे अध्यापकः अस्मि। गते पाठे समासस्य परिचयः, समासस्य प्रभेदाः, समासस्य लक्षणानि, समासस्य लक्षणानां युक्तायुक्तविचारः, ततः परं समासाय उपयुज्यमानानि अतिसामान्यसूत्राणि, ततः परम् अव्ययीभावसमासस्य अव्ययं विभक्तिसमीपसमृद्धिवृद्ध्यर्थाभावाप्यय सम्प्रतिशब्दप्रादुर्भाव पश्चाद्यथानुपूर्व्य यौगपद्यसादृश्यसम्पत्तिसाकल्यान्तवचनेषु इति सूत्रमधिकृत्य च दृष्टम्। अधुना अस्मिन् पाठे तत्पुरुषसमासमधिकृत्य पश्यामः। तत्र आदौ तत्पुरुषसमासे पाणिनिना आदृतः क्रमः, ततः परं तत्पुरुषसमासस्य प्रभेदाः, ततः परं तत्र तत्पुरुषसमाससूत्राणां यावत् शक्यमत्र व्याख्या क्रियते। पाणिनिना 50 सूत्राणि तत्पुरुषसमासविधानार्थं रचितानि। द्वितीयाध्यायस्य प्रथमे पादे 22 सूत्रमस्ति तत्पुरुषः इति। इदम् अधिकारसूत्रं च भवति, संज्ञासूत्रं च भवति। सर्वेषाम् अधिकारसूत्राणाम् अधिकारस्य अवधिः वर्तते। इदं च तत्पुरुषः इति सूत्रं शेषो बहुव्रीः इति सूत्रात् पूर्वपर्यन्तम् अधिक्रियते। तथा च तावत्पर्यन्तं यानि सूत्राणि सन्ति तैः सूत्रैः विधीयमानानां समासानां तत्पुरुषः इति संज्ञा। तत्र मध्ये दिक्सङ्ख्ये संज्ञायां तद्धितार्थो द्रवदसमाहारे च इति सूत्रद्वयं वर्तते। आभ्यां सूत्राभ्यां विहितस्य समासस्य संख्यापूर्वो द्विगुः इत्यनेन सूत्रेण द्विगुसंज्ञा, ततः परं द्विगुसंज्ञायां लब्धायां द्विगुश्च इति सूत्रेण तत्पुरुषसंज्ञा च भवति। तत्रैव तत्पुरुषसमानाधिकरणकर्मधारयः इत्यपि वर्तते। अतः कर्मधारयसंज्ञापि तत्पुरुषस्य कश्चन अवान्तरभेदः एव। अतः द्विगुः कर्मधारयः एतदपि तत्पुरुषस्य अवान्तरभेदः इति मन्तव्यः। तत्पुरुषसमासे पाणिनिना आदृतः क्रमःस्तु पाणिनिः तत्पुरुषसमासविधानाय 50 सूत्राणि अरचयत्। तत्र तत्पुरुषसमासविधायकप्रकरणे आदौ द्वितीयान्तस्य समर्थेन सुबन्तेन समासः, ततः परं तृतीयान्तस्य, ततः परं चतुर्थ्यन्तस्य, पञ्चम्यन्तस्य च समर्थेन सुबन्तेन समासः विहितः। ततः पश्चात् षष्ठ्यन्तस्य समर्थेन सुबन्तेन समासम् अनुक्त्वैव सप्तम्यन्तस्य समर्थेन सुबन्तेन समासः विहितः पाणिनिना। तदनन्तरं कर्मधारयसंज्ञां विधाय कर्मधारयसमासं विधाय ततः पश्चात् षष्ठ्यन्तस्य समर्थेन सुबन्तेन समासः विहितः। ततः पश्चात् षष्ठ्यन्तस्य समासनिषेधः कृतः अस्ति पाणिनिना। अन्ते गतिसमासः उपपदसमासश्च विहितोऽस्ति अत्र पाणिनीयशब्दानुशासने। अयं क्रमः अत्र तत्पुरुषसमासप्रकरणे वयं द्रष्टुं शक्नुमः। ततः परं तत्पुरुषसमासस्य प्रभेदाः। अयं प्रभेदः सम्भवति द्वितीया तत्पुरुषः, तृतीया तत्पुरुषः, चतुर्थी तत्पुरुषः, पञ्चमी तत्पुरुषः, षष्ठी तत्पुरुषः, सप्तमी तत्पुरुषः, नई तत्पुरुषः, कर्मधारयः, द्विगुः, गतिसमासः, उपपदसमासः इति एवं तत्पुरुषसमासस्य भेदः अत्र कश्चन कल्पयितुं शक्यते। तत्र आदौ प्रथमः यः वर्तते तत्र द्वितीया तत्पुरुषः, तत्र एकं सूत्रमधिकृत्य प्रतिपादयामि। द्वितीया तत्पुरुषसमासः तत्र तस्मिन् प्रकरणे प्रथमं सूत्रं वर्तते द्वितीया श्रुतातीतपतितगतात्यस्तप्राप्तापन्नैः इति। सुबामन्त्रिते पराङ्गवत्स्वरे इत्यस्मात् सूत्रात् सुप् इति, सह सुपा इत्यस्मात् सूत्रात् सुपा इति च अनुवर्तते। पूर्वोक्तवत् सुप् इति प्रत्ययस्य संज्ञा इति कारणात् प्रत्ययग्रहणे यस्मात् सह विहितः तदादे तदन्तस्य ग्रहणम् इति परिभाषया सुबन्तस्य ग्रहणं भवति। द्वितीया इत्यपि अम् औक्षस् एतेषां त्रयाणां प्रत्ययानां संज्ञा भवति। प्राचां संज्ञा अत्र पाणिनीयशब्दानुशासने च अङ्गीक्रियते। अतः द्वितीया इत्यपि प्रत्ययस्य संज्ञा इति कारणात् अत्रापि प्रत्ययग्रहणे तदन्तग्रहणम् इत्यतः द्वितीया इति शब्देन द्वितीयान्तम् उपस्थाप्यते। एवं च द्वितीयान्तं सुबन्तम् इत्यर्थः लब्धः। द्वितीयान्तं सुबन्तं श्रुतातीतपतितगतात्यस्तप्राप्तापन्नैः, तस्य च सुबन्तं सुबन्तेन इत्यर्थः लब्धः सुप् सुपा इत्यस्मात्। सुबन्तेन इति तावत् श्रुतातीतपतितगतात्यस्तप्राप्तापन्नैः इत्यस्य विशेष्यं भवति। श्रुतातीतपतितगतात्यस्तप्राप्तापन्नैः इत्येतत् तद्विशेषणं, सुबन्तेन इत्यस्य विशेषणं। यद्यपि सुबन्तेन इत्यस्य श्रुतातीतपतितगतात्यस्तप्राप्तापन्नैः इत्येतद्विशेषणं, तथापि येन विधिस्तदन्तस्य इति सूत्रेण अत्र तदन्तविधिर्न भवति। समासप्रत्ययविधौ प्रतिषेधः इति वार्तिकेन निषेधात्। अतः द्वितीयान्तं सुबन्तं श्रुतादिप्रकृतिकैः सुबन्तैः सह समस्यते इति। एवं च श्रुतान्तप्रकृतिकैः सुबन्तैस्तु समासो नास्ति, समासप्रत्ययविधौ प्रतिषेधः इत्युक्तत्वात्।
अतः कृष्णं श्रुतः कृष्णश्रुतः, दुःखम् अतीतः दुःखातीतः, गर्तं पतितः गर्तपतितः इत्यादीनि उदाहरणानि सिद्ध्यन्ति। अर्थात् कृष्णमिति द्वितीयान्तस्य केवलं श्रुतप्रकृतिकसुबन्तेन श्रुतः इति सुबन्तेन सह समासो भवति, न तु श्रुतान्तशब्देन समासः नास्ति। कृष्णं परमश्रुतः इत्यत्र कृष्णमिति द्वितीयान्तस्य परमश्रुतः इति श्रुतान्तप्रकृतिकसुबन्तेन सह समासो नास्ति। एवं च कृष्णं श्रुतः कृष्णश्रुतः, दुःखम् अतीतः दुःखातीतः, गर्तं पतितः गर्तपतितः इत्यादीनि उदाहरणानि सिद्ध्यन्ति। तदपरमत्रैव द्वितीया तत्पुरुषसमासविधायकप्रकरणे स्वयं तेन कठ्वाक्षेपे सामी कालः अत्यन्तसंयोगे च इति सूत्राणि वर्तन्ते। तत्र स्वयं तेन इत्यनेन सूत्रेण स्वयमित्यव्ययस्य तान्तेन सुबन्तेन सह समासो विधीयते। तेन स्वयंकृतस्य अपत्यं स्वायंकृतिः इति रूपं सिद्धं भवति। कठ्वाक्षेपे इति सूत्रं तत्र सह सुपा इत्यतः सुपा इत्यनुवर्तते, सुपिति पदं च अनुवर्तते, द्वितीया इति च अनुवर्तते। अतः सर्वत्र प्रत्ययग्रहणात् तदन्तग्रहणम्। अतः द्वितीयान्तं सुबन्तं तान्तप्रकृतिकेन कट्वा इत्येतद् द्वितीयान्तं सुबन्तं तान्ततेन इति च अनुवर्तते, तान्तप्रकृतिकेन सुबन्तेन सह समस्यते इत्यर्थः लब्धः। कठ्वाम् आरूढः कठ्वारूढः इति लक्ष्यं सिद्ध्यति। एवमेव सामी इत्यव्यस्य तान्तेन समासो विधीयते। सामी कृतं सामी कृतं, सामी इति अव्ययं भवति। कालः तेन इत्यनुवर्तते, सुप्सुपा इत्यनुवर्तते। तदन्तविधिः कालवाचकं सुबन्तं तान्तप्रकृतिकेन सुबन्तेन सह समस्यते इत्यर्थः सिद्धः। अहः अतिसृताः अहरतिसृताः, रात्रिं संक्रान्ताः रात्रिसंक्रान्ताः इत्यादीनि रूपाणि सिद्ध्यन्ति। अत्यन्तसंयोगे च इति सूत्रं तत्र कालाः इत्यनुवर्तते, आरम्भसामर्थ्यात् तेन इति निवृत्तं, द्वितीया इत्यनुवर्तते, सुप्सुपा इति च अनुवर्तते। अतः तदन्तविधिः भवति। तथा च कालवाचकं द्वितीयान्तं सुबन्तं समर्थेन सुबन्तेन सह समस्यते अत्यन्तसंयोगे सति, अत्यन्तसंयोगे गम्यमाने इत्यर्थः लब्धः। मुहूर्तं सुखं मुहूर्तसुखम्, अत्र मुहूर्तकालं यावत् सम्पूर्णं सुखमस्ति इति तात्पर्यम्। अत्र अत्यन्तसंयोगः वर्तते। सुखस्य तत् कालवाच्येन सह व्याप्तिः पूर्णतया वर्तते इति तात्पर्यम्। एवं च अत्यन्तसंयोगः यत्र प्रतीयते तत्रैव अयं समासो भवति। यदि अत्यन्तसंयोगो नास्ति तर्हि समासः नास्ति। तदुत्तरं तृतीया तत्पुरुषसमासः। तत्र मुख्यं सूत्रं वर्तते तृतीया तत्कृतार्थेन गुणवचनेन इति। अत्रापि सुभामन्त्रिते पराङ्गवत्सुर इत्यस्मात् सूत्रात् सुबित्यनुवर्तते, सह सुपा इत्यस्मात् सूत्रात् सुपा इत्यनुवर्तते। तृतीया इत्यपि टाभ्याम्बिस् एतेषां त्रयाणां प्रत्ययानां संज्ञा, अतः तदन्तविधिः ग्राह्यः। तथा च तृतीयान्तं सुबन्तं सुबन्तेन सह, कीदृशसुबन्तेन सह? तत्कृत इति पदम् अत्र लुप्ततृतीयाकं पदम्। एवं च तृतीयान् तत्कृत इत्यस्य गुणवचनेन इत्यस्य विशेषणम्। एवं च तृतीयान्तार्थकृतगुणवचनेन इत्यर्थः लब्धः। तेन कृतं तत्कृतं, केन कृतं? तृतीयान्तार्थकृतम्। एवं च तृतीयान्तार्थकृतेन गुणवचनेन सह तृतीयान्तं समस्यते, तदा अर्थशब्देन च समस्यते तृतीयान्तम् इत्यर्थः सिद्ध्यति। तत्र तृतीयान्तस्य तृतीयान्तार्थकृतगुणवचनेन सह समासस्य उदाहरणं शङ्कुलया खण्डः शङ्कुलाखण्डः। शङ्कुलटा खण्डसु इत्यवस्थायां तृतीया तत्कृतार्थेन गुणवचनेन सूत्रेण समासे समासाद्वा प्रायसंज्ञा प्रातिपदिकत्वात् सुपः लुकि शङ्कुलाखण्ड इति जाते। ततः परं तस्मात् प्रातिपदिकात् सुबुत्पत्तौ वृत्वे विसर्गे शङ्कुलाखण्डः इति रूपं सिद्धं। सर्वत्रापि समासः अलौकिकविग्रहवाक्यां बोध्यः। अयं तु प्रथमपाठे एव निरूपितः वर्तते। अन्यथा कः दोषः स्यात् लौकिकविग्रहवाक्ये समासस्य प्रवृत्त्यङ्गीकारे। अतः पूर्वोक्तेषु द्वितीया तत्पुरुषप्रकरणे च यानि उदाहरणानि निरूपितानि तत्र च समासः अलौकिकविग्रहवाक्ये एव बोध्यः। ततः परं तृतीयान्तस्य अर्थशब्देन सह समासे उदाहरणं धान्येन अर्थः धान्यार्थः इत्युदाहरणं सिद्ध्यति। ततः परं सूत्रमस्ति पूर्वसदृशसमोणार्थकलह निपुणमिश्रश्लक्ष्णैः। तृतीया तत्कृतार्थेन गुणवचनेन इत्यस्मात् सूत्रात् तृतीया इति पदमनुवर्तते, सुप्सुपा इत्यनुवर्तते। अतः पूर्वोक्तवत् प्रत्ययग्रहणात् तदन्तग्रहणं भवति। तृतीयान्तं सुबन्तं पूर्वसदृशसम ऊणार्थकशब्दैः ऊणार्थक ततः परं कलह निपुण मिश्रश्लक्ष्णैः एतैः शब्दैः सह समस्यते इत्यर्थः सिद्धः। मासेन पूर्वः मासपूर्वः, मात्रा सदृशः मातृसदृशः, पित्रा समः पितृसमः इत्यादीनि उदाहरणानि। तृतीयान्तस्य ऊणार्थकशब्दैः सह समासे उदाहरणं माशेन ऊणं माशोणं, माशेन विकलं माशविकलं। ततः परं वाचाकलः वाक्कलहः, आचारेण निपुणः आचारनिपुणः, गुडेन सम्मिश्रः गुडसम्मिश्रः, आचारेण श्लक्ष्णः आचारश्लक्ष्णः इत्यादीनि उदाहरणानि सिद्ध्यन्ति। एवं च एतैः शब्दैः सह तृतीयान्तस्य समासे सति इमानि उदाहरणानि सिद्धानि भवन्ति। तृतीयान्तस्य अवरशब्देन च समासो विधीयते अवरस्योपसंख्यानम् इति। एवं च मास अवरः नाम कनिष्ठः इत्यर्थः। मासेन अवरः मासावरः
ततः परम् अपरं मुख्यं सूत्रं वर्तते अस्मिन् तृतीया तत्पुरुषसमासविधायकप्रकरणे कर्तृकरणे कृता बहुलम् इति। तृतीया तत्कृतार्थेन गुणवचनेन इत्यस्मात् सूत्रात् तृतीया इत्यनुवर्तते, सुप्-सुपा इत्यनुवर्तते। प्रत्ययग्रहणात् तदन्तग्रहणं। तृतीया इत्यस्य कर्तृकरणे इति विशेषणं। कर्तरि करणे च यत् तृतीयान्तं प्रत्ययग्रहणे तदन्तग्रहणात् तृतीयान्तं सुबन्तं सुबन्तेन इत्यर्थः लब्धः। एवं च तृतीयान्तं सुबन्तं कीदृशं तृतीयान्तं? कर्तरि या तृतीया तदन्तं यत् सुबन्तं अथवा करणे या तृतीया तदन्तं यत् सुबन्तम् इत्यर्थः लब्धः। एवं च कृदन्तेन सह समस्यते, बहुलम् इत्युक्तम्। एवं कृत् इत्यपि प्रत्ययः, कृततिङ् इति सूत्रं वर्तते। तिङ् भिन्नाः प्रत्ययाः धातोः परत्र विहिताः, ये तिङ् भिन्नाः प्रत्ययाः ते कृत् सम्यगाः भवन्ति। तथा च कृत् प्रत्ययान्तेन सुबन्तेन सह तृतीयान्तस्य कर्तरिकरणे च या तृतीया तदन्तस्य समासो भवति इत्यस्य सूत्रस्य अर्थः लब्धः। कर्तृकरणयोस्तृतीया इत्यनेन सूत्रेण कर्तरिकरणे च तृतीयाया विधानात् कर्तृकरणे इति तृतीया इत्यस्य विशेषणम् इत्यर्थः लब्धः। हरिणा त्रातः हरित्रातः, हरिटा त्रातसु इत्यवस्थायां त्रात इति कृदन्तं, त्रायिं पालने इत्यस्मात् धातोः तप्रत्यये कृते त्रातः इति रूपं। त्रात तप्रत्ययः तिङ् भिन्नप्रत्ययः धातोर्विहितः, अतः स कृत् सम्यकः। एवं च कृदन्तं त्रात इति कृदन्तम्, अतः हरिणा इति तृतीयान्तस्य त्रात इति कृदन्तेन सह समासो भवति। हरिटा त्रातसु इत्यवस्थायां कर्तृकरणे कृता बहुलम् इति सूत्रेण समासे समासत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् सुपः लुकि हरित्रात इति जाते विशिष्टस्य प्रातिपदिकसंज्ञाया सत्वात् ततः परत्र पुनः सुपि ऋत्वे विसर्गे च कृते हरित्रातः इति रूपम्। इदं कर्तरि तृतीयान्तस्य कृदन्तेन समासे उदाहरणं। न कैः निर्भिन्नः न कनिर्भिन्नः, इदं करणे तृतीयान्तस्य कृदन्तेन सह समासे उदाहरणम्। अत्र बहुलग्रहणात् क्वचित् कर्तरि तृतीयान्तस्य वा करणे तृतीयान्तस्य वा कैश्चित् कृदन्तैः समासो नास्ति। दात्रेण लूणवान् इत्यत्र तवतु प्रत्ययान्तेन समासो नास्ति। लेखिन्या लिखितवान्, अत्रापि समासो न दृश्यते अत्र बहुलग्रहणात्। अत्र कश्चन प्रश्नः समुदेति, नकैः इत्यस्य निर्भिन्नः इति शब्देन कथं समासः? यतः सूत्रेण तावत् तृतीयान्तस्य कर्तरि वा करणे वा यत् तृतीयान्तं तस्य कृदन्तेन सह समासो विधीयते। नखैः इति तृतीयान्तस्य निर्भिन्नः इति शब्देन समासो विधीयते। तत् कथम् उपपद्यते? यतः विधिधातोः तप्रत्यये कृते भिन्नः इति रूपं, तत् कृदन्तं स्यात् नाम। निर्भिन्नशब्दस्तु कृदन्तं नास्ति, कृदन्तान्तं तत्। तर्हि करणे यत् तृतीयान्तं तस्य कृदन्तान्तेन निर्भिन्नशब्देन कथं समासः इति प्रश्नः जायते। अतः तस्य समाधानम् उच्यते। प्राचीनव्याकरणे कृद्ग्रहणे गतिकारकपूर्वस्यापि इति काचित् परिभाषा वर्तते। कृद्ग्रहणे न केवलं कृदन्तं गृह्यते, अपि तु गतिसंज्ञासहित कारकसहितकृदन्तस्य ग्रहणं कर्तव्यम् इति तस्याः परिभाषायाः अर्थः। अर्थात् कृद्ग्रहणे सः प्रत्ययः, अतः प्रत्ययग्रहणपरिभाषया कृदन्तं गृह्यते। तत्रापि केवलं कृदन्तं न गृहीतव्यम्, अपि तु गतिसम्यकविशिष्टं कृदन्तं कारकविशिष्टं कृदन्तं गृहीतव्यम् इति तात्पर्यम्। तथा च कर्तरिकरणे च या तृतीया तदन्तस्य न केवलं कृदन्तेन समासः, अपि तु कृदन्तान्तेन अर्थात् गतिपूर्वक कारकपूर्वकृदन्तान्तेनापि समासो भवति इत्यर्थः सिद्धः। अतः तया परिभाषया नकैः इति करणे तृतीयान्तस्य निर्भिन्नः इति कृदन्तान्तेनापि समासो भवति। निर् इति गतिसंज्ञकः, अतः कृदन्तेनापि समासो भवति। अतः नकैः निर्भिन्नः न निर्भिन्नः इति रूपसिद्धौ न किञ्चित् बाधकं दृश्यते अत्र। ततः परम् अत्रैव तृतीया तत्पुरुषसमासविधायकप्रकरणे कृत्तेरधिकार्थवचने इति सूत्रम्, अन्नेन व्यञ्जनं भक्ष्येन मिश्रीकरणम् इति सूत्रं दृश्यते। कृत्तेरधिकार्थवचने इति सूत्रेण काकपेय वातच्छेद्यम् इत्यादीनि लक्ष्याणि सिद्ध्यन्ति। अन्नेन व्यञ्जनम् इति सूत्रेण दद्योदनः इत्यादीनि लक्ष्याणि सिद्ध्यन्ति। भक्ष्येन मिश्रीकरणम् इत्यनेन सूत्रेण गुडेन धानाः गुडधानाः इत्यादीनि लक्ष्यानि सिद्ध्यन्ति। एतेषां सूत्राणां व्याख्या ग्रन्थतः विशेषतः अवलोकनीया। इत ऊर्ध्वं चतुर्थी तत्पुरुषसमासमधिकृत्य ब्रवीमि। पाणिनि तावत् एकेनैव सूत्रेण चतुर्थी तत्पुरुषसमासस्य विधानं करोति। चतुर्थी तदर्थार्थबलिहितसुखरक्षितैः इति सूत्रम्। अत्र सुभामन्त्रिते पराङ्गवत्स्वर इत्यस्मात् सूत्रात् सुभ इति, सः सुभा इत्यस्मात् सूत्रात् सुभा इति पदम् अनुवर्तते। चतुर्थी इति ङेभ्यां बिभ्यस् एतेषां त्रयाणां प्रत्ययानां संज्ञा, अतः सर्वत्रापि प्रत्ययग्रहणपरिभाषया तदन्तग्रहणं भवति। एवं चतुर्थ्यन्तं सुबन्तं सुबन्तेन सह इत्यर्थः लब्धः। चतुर्थ्यन्तवाच्याय यद् वाच्यकं तेन सुबन्तेन अर्थादिविश्च सुबन्तैः चतुर्थ्यन्तं सुबन्तं समस्यते इत्यस्य सूत्रस्य अर्थः सिद्ध्यति। तदर्थः तस्मै इदं तदर्थं, तदर्थेन तदर्थेन, तस्मै इत्यनेन चतुर्थ्यन्तार्थः परामृश्यते। चतुर्थ्यन्तस्य चतुर्थ्यन्तं यत्पदं तस्य यो अर्थः तः सः परामृश्यते। तस्मै चतुर्थ्यन्तार्थाय
यदस्ति तदर्थेन सह चतुर्थ्यन्तस्य समासो भवति। अर्थशब्देन सह समासो भवति, बलिशब्देन सह समासो भवति, हितशब्देन सह समासो भवति, सुखशब्देन सह समासो भवति, रक्षितशब्देन च समासो भवति चतुर्थ्यन्तस्य। अत्र तदर्थेन प्रकृतिविकृतिभाव एव गृह्यते बलिरक्षितग्रहणात् ज्ञापकात्। अन्यथा भूतेभ्यो बलिः भूतबलिः गवे तृणम् इत्यादौ बलेः भूतार्थत्वात् तृणस्य गवार्थत्वात् तदर्थग्रहणेनैव सिद्धे बलिरक्षितग्रहणं व्यर्थम्। अतः तद्व्यर्थं सत् ज्ञापयति अत्र तदर्थशब्देन प्रकृतिविकृतिभाव एव गृह्यते इति। यूपायदारु यूपदारु इति तादर्थ्यस्य उदाहरणम्। अर्थेन नित्यसमासः विशेष्यलिङ्गताच् इति वक्तव्यम् इति कारणात् अयं समासः नित्यसमासो भवति। द्विजाय अयं द्विजार्थः सूपः, द्विजायेयं द्विजार्थाय वागूः, द्विजायेदं द्विजार्थं पयः इति अर्थशब्देन यः समासः सः नित्यो भवति। ततः परं भूतेभ्यः इति चतुर्थ्यन्तस्य बलिः इति सुबन्तेन सह समासो भवति। भूतेभ्यो बलिः भूतबलिः, गवे हितं गोहितं, गवे सुखं गोसुखं, गवे रक्षितं गोरक्षितं, गवे हितं गो ङे हितसु इत्यवस्थायां चतुर्थी तदर्थार्थबलिः हितसुखरक्षित इति सूत्रेण समासे समासत्वात् प्रातिपदिकसंज्ञा सुब्लुकि च कृते गोहित तस्मात् सुबुत्पत्तौ सुप्रत्ययस्य अमादेशे पूर्वरूपे गोहितम् इति रूपम्। एवं गोसुखं गोरक्षितम् इत्यादीनि रूपाणि च ऊह्यानि। एवं च अत्र चतुर्थ्यन्तम् इत्यस्य प्रथमान्ते निर्दिष्टत्वात् प्रथमानिर्दिष्टं समासोपसर्जनम् इति सूत्रेण तेषाम् उपसर्जनसंज्ञा, अतः तस्य पूर्वनिपातः। एवं अन्यत्रापि द्वितीया तत्पुरुषसमासप्रकरणे च द्वितीयान्तम् इत्यस्य प्रथमानिर्दिष्टत्वात् तृतीया तत्पुरुषसमासप्रकरणे तृतीया इत्यस्य प्रथमायां निर्दिष्टत्वात् तयोः उपसर्जनसंज्ञायां द्वितीयान्तस्य तृतीयान्तस्यैव तत्रापि समासे पूर्वप्रयोगः बोध्यः। इत ऊर्ध्वं पञ्चमी तत्पुरुषसमासः। अत्र पञ्चमी भयेन इति सूत्रं विरचितं पाणिनिना। सुभामन्त्रिते पराङ्गवत्सुर इत्यस्मात् सुपिति सः सुपा इत्यस्मात् सूत्रा सुपा इत्यनुवर्तते। पञ्चमे इति ङसिभ्यां भ्यस् एतेषां त्रयाणां प्रत्ययानां संज्ञा, अतः पूर्वोक्तवत् तदन्तग्रहणम्। एवं च पञ्चम्यन्तं सुबन्तं भयशब्देन सुबन्तेन सह समस्यते इत्यर्थः लब्धः। चोरात् भयं चोरभयं, चोर ङसि भयसु इत्यवस्थायां पञ्चमी भयेन सूत्रेण समासे समासः प्रातिसंज्ञा प्रातिपदिकत्वात् सुपः लुकि चोरभय इति जाते विशिष्टात् सुप्रत्यये तस्य अमादेशे पूर्वरूपे चोरभयम् इति रूपं सिद्धम्। पञ्चम्यन्तस्य केवलं भयशब्देन सह समासो विहितः सूत्रेण। वार्तिककृत चोरभीः इत्यादि रूपसिद्धये वार्तिकम् आरब्धवान् भयभीत भीति भीबिरिति वाच्यम् इति। इञ्च पञ्चम्यन्तम् एतैः भयशब्देन भीतशब्देन भीतिशब्देन भीशब्देन च समस्यते इति। तेन वृकाद् भीतः वृकभीतः वृकाद् भीतिः वृकभीतिः वृकाद्भीः वृकभीः इत्यादीनि उदाहरणानि च सिद्ध्यन्ति। अपरश्च कश्चन भयनिर्गतजुगुप्सुभिरिति वक्तव्यम् इति वार्तिकम् आरब्धवान्। च पञ्चम्यन्तस्य भयशब्देन निर्गतशब्देन जुगुप्सुशब्देन च समासो भवति। तेन अधर्मजुगुप्सुः ग्रामनिर्गतः इत्यादि रूपाणि च सिद्ध्यन्ति। ततः परं पाणिनिना अपरं सूत्रं विरचितं स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन इति। अत्र पञ्चमी भयेन इत्यस्मात् सूत्रात् पञ्चमी इत्यनुवर्तते। सुभामन्त्रिते पराङ्गवत्सुरात् इत्यस्मात् सूत्रात् सुबिति पदं सह सुपा इत्यस्मात् सुबा इति पदम् अनुवर्तते। प्रत्ययग्रहणपरिभाषया तदन्तग्रहणं तेन इति पदं वर्तते, सोऽपि प्रत्ययः अत्र सर्वत्र तदन्तग्रहणम्। एवं च पञ्चम्यन्तं सुबन्तम् इत्यर्थः लब्धः। पञ्चम्यन्तं सुबन्तं तां तेन तदपि स्तोकान्तिकदूरार्थकृच्छ्राणि तेन तां तेन च समस्यते पञ्चम्यन्तम् इत्यर्थः लब्धः अस्य सूत्रस्य। अत्र अन्तशब्दः अन्तिकदूर आभ्यां सह सम्बध्यते। अन्तिकार्थशब्दैः सह दूरार्थकशब्दैः सह पञ्चम्यन्तस्य समासो भवति इति। स्तोकान्तिकदूरशब्दैः सह प्रत्येकं सम्बध्यते। एवं च स्तोकान्तिकदूरार्थकशब्दैः सह कृच्छ्रशब्देन च सह पञ्चम्यन्तस्य समासो भवति इत्यर्थः सिद्धः। स्तोकात् मुक्तः स्तोक ङसि मुक्तसु इत्यवस्थायाम् अत्र समासः अनेन सूत्रेण स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन इति सूत्रेण समासः समासः प्रातिपदिकसंज्ञाया सत्वात् सुपः लुकि प्राप्ते तत्र पञ्चम्या स्तोकादिभ्यः इति सूत्रेण तत्र पञ्चम्याः अलुक्, अतः पञ्चमी प्रत्ययः तत्र तथैव तिष्ठति। ततः परत्र विद्यमानः केवलं सुप्रत्ययः लुप्यते। स्तोक ङस् मुक्त इति जाते ङसि प्रत्ययस्य आतादेशे सवर्णदीर्घे स्तोकात् मुक्त इति जाते तकारस्य यरनुनासिक अनुनासिको वा इति सूत्रेण अनुनासिकादेशे स्तोकान् मुक्त इति जाते विशिष्टात् सुप्रत्यये स्तोकान् मुक्तः इति रूपं सिद्धम्। एवं अन्तिकादागतः अभ्यासादागतः दूरादागतः विप्रकृष्टादागतः कृच्छ्रागागतः इत्यादीनि रूपाणि सिद्ध्यन्ति। एवं च अत्र समासेषु सुपोधातु प्रातिपदिकसूत्रेण लुकि प्राप्ते पञ्चम्या स्तोकादिभ्यः इत्यनेन सूत्रेण सुब्लुक् निषिध्यते इति अयम् अंशः द्रष्टव्यः। पूर्वोक्तवत् अत्रापि पञ्चम्यन्तम् इत्यस्य प्रथमायां निर्दिष्टत्वात् तस्य उपसर्जनसंज्ञा पञ्चम्यन्तस्य च पूर्वप्रयोगो भवति। ततः परं
अस्य क्रमः सप्तमी तत्पुरुषसमासस्य क्रमः वर्तते। पञ्चम्यन्तस्य समासम् उक्त्वा ततः परं षष्ट्यन्तसमासानोक्तः पाणिनिना साक्षात् सप्तम्यन्तसमासम् आरब्धवान्। अतः सप्तमी तत्पुरुषसमासप्रकरणस्य आरम्भः। तत्र मुख्यं सूत्रं वर्तते सप्तमी शौण्डैः इति। सुप् इत्यनुवर्तते, सुपा इति च अनुवर्तते, सप्तमी इति च ङी ओ सुप् एतेषां त्रयाणां प्रत्ययानां संज्ञा, अतः तदन्तग्रहणम्। एवं च सप्तम्यन्तं सुबन्तं सुबन्तेन सह समस्यते। कीदृशसुबन्तेन सह? शौण्डैः इति बहुवचननिर्देशः शौण्डादिगणः कश्चन अत्र कल्प्यते। तथा च सप्तम्यन्तं शौण्डादिगणपठितैः शब्दैः सुबन्तैः सह समस्यते इति अर्थसिद्धः अस्य सूत्रस्य। अक्षेषु शौण्डः अक्षशौण्डः, अक्षेषु प्रवीणः अक्षप्रवीणः, अक्षेषु पटुः अक्षपटुः इत्युदाहरणानि सिद्ध्यन्ति। शौण्डैः इति बहुवचननिर्देशः शौण्डादिगणः अत्र कश्चन अभिप्रेतः। एवं च अत्र शौण्डादिगणकल्पनायां बहुवचननिर्देशः कारणत्वेन कल्प्यते। ततः परम् अत्र अपरं सूत्रमस्ति क्षेपे इति सूत्रम्। अत्र क्षेपे इत्यस्मिन् सूत्रे सुप् सुपा इत्यनुवर्तते, सप्तमी इति च अनुवर्तते, अतः प्रत्ययग्रहणे तदन्तग्रहणं। तेन अहोरात्रावयवः इत्यस्मात् सूत्रात् तेन इत्यनुवृत्तं, सोऽपि प्रत्ययः, अतः प्रत्ययग्रहणपरिभाषया तदन्तग्रहणं। तथा च सप्तम्यन्तं सुबन्तं तान्तेन सुबन्तेन सह समस्यते। कदा? क्षेपे, निन्दायां गम्यमानायाम् इत्यर्थः सिद्धः। नकुलेन स्थितं नकुलस्थितम्, अत्र तृतीया तत्कृत कर्तृकरणे कृता बहुलमिति सूत्रेण समासो भवति। नकुलेन स्थितं नकुलस्थितम् इति रूपं सिद्धं। नकुलकर्तृकस्थितिः इत्यर्थः लब्धः। एवं च अवतप्ते नकुलस्थितम्, अवतप्ते नकुलस्थितम्, अवतप्ते नकुलस्थितम् इत्युदाहरणम्। अवतप्ते प्रदेशे नकुलस्य स्थितिः यथा वर्तते तद्वत् वर्तते भवतामपि स्थितिः इति तात्पर्येण इदं वचनं वर्तते। अत्र अवतप्त ङी नकुलस्थित सु इत्यवस्थायां क्षेपे इति निन्दा गम्यते। अतः अत्र क्षेपे इति सूत्रेण समासे कृते समासत्वात् प्रातिपदिकसंज्ञा सुपः लुकि प्राप्ते तत्र सूत्रमारब्धं तत्पुरुषे कृतिबहुलम् इति। तत्र तेन सूत्रेण सप्तम्याः अलुगत्र, अतः अवतप्त ङी नकुलस्थित इति जाते गुणे च कृते अवतप्ते नकुलस्थित विशिष्टा सुबुत्पत्तौ अमादेशे पूर्वरूपे अवतप्ते नकुलस्थितम् इति रूपं सिद्धं। पूर्वोक्तवत् तत्र कृद्ग्रहणे गतिकारकपूर्वस्यापि इति सूत्रेण अत्र तान्तेन समासे विहिते तान्तान्तेन कारकपूर्वकतान्तेनापि समासः सिद्ध्यति। अत्र अवतप्ते इत्यस्य सप्तम्यन्तस्य कारकपूर्वकतान्तेनापि समासो भवति। कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषया तप्रत्ययान्तान्तेनापि सप्तम्यन्तस्य समासो अत्र बोध्यः। तेन अवतप्ते इति सप्तम्यन्तस्य नकुलस्थितम् इति तप्रत्ययान्तान्तेनापि समासे कृते अवतप्ते नकुलस्थितम् इति रूपं सिद्ध्यति। ततः परम् अपरम् एकं मुख्यं सूत्रं वर्तते अत्र तत् सप्तमी तत्पुरुषसमासप्रकरणे पात्रे समितादयश्च इति। पूर्वस्मात् सूत्रात् क्षेपे इति पदम् अनुवर्तते। अस्मिन् गणे ये शब्दाः पठिताः ते निपात्यन्ते। कदा? क्षेपे, निन्दायाम् एते शब्दाः निपात्यन्ते। पात्रे समितादयः शब्दाः कृतसमासादिकार्याः अत्र गणे निपात्यन्ते। तदपि क्षेपे गम्यमाने सति अत्र पात्रे समिताः, पात्रे एव समिताः, पात्रे समिताः, अत्र अलुक् च निपात्यते। अत्र भोजनसमये एव सङ्गताः न तु कार्ये इत्यर्थः। गेहे शूराः, गृहे एव शूरः न तु गृहात् बहिः इति तात्पर्यं। कूपमण्डूकः, गेहे नर्दी इत्युदाहरणानि सिद्ध्यन्ति। अत्र सूत्रे चकारः अवधारणार्थः। तेन अत्र एतेषां समस्तपदानां समासान्तरप्रवेशो न भवति। परमाः पात्रे समिताः इत्यत्र पात्रे समितशब्दस्य परम इति पदान्तरेण समासो नास्ति। अतः परमाश्च ते पात्रे समिताः, परमाः पात्रे समिताः इति व्यस्तमेव भवति, तत्र समासस्य प्रसङ्गो नास्ति। एतदर्थमेव अत्र च शब्दः अवधारणार्थे कृतः वर्तते। इतः परं समानाधिकरणतत्पुरुषसमासः विहितः। तत्र मुख्यं सूत्रं वर्तते दिक्सङ्ख्ये संज्ञायाम् इति। तत्र पाणिनिः संज्ञायां दिग्वाचकस्य समानाधिकरणेन समासं विददाति दिक्सङ्ख्ये संज्ञायाम् इति सूत्रेण। पूर्वकालैक सर्वजर पुराण नवकेवला समानाधिकरणेन इत्यस्मात् सूत्रात् समानाधिकरणेन इति पदम् अनुवर्तते। सुभामन्त्रिते पराङ्गवत्सुर इत्यस्मात् सूत्रात् सुभ इत्यनुवर्तते। सहसुभ इत्यस्मात् सूत्रात् सुपा इत्यनुवर्तते। समानाधिकरणेन प्रत्ययग्रहणात् तदन्तग्रहणं। सुबन्तमिति तावत् दिक्सङ्ख्ये इत्यस्य विशेषणम्। एवं च दिक्सङ्ख्ये सुबन्ते, दिग्वाचकं सुबन्तं, संख्यावाचकं च सुबन्तं। समानाधिकरणेन सुबन्तेन सह समस्यते। कदा? संज्ञायां गम्यमानायां सत्याम् इत्यर्थः लब्धः। तथा च विशेषणं विशेषेण बहुलम् इति सूत्रेणैव अत्र समासे सिद्धे संज्ञायाम् एव इति नियमार्थमिदं सूत्रम्। अतः पूर्वाचासौ इषुकामशमी, पूर्वेषु कामशमी, अत्र दिग्वाचकस्य इषुकामशमी इति समानाधिकरणेन सह समासः भवति। समासोत्तरं यदि संज्ञाया प्रतीतिरस्ति चेत् तदानीं समासः कर्तव्यः। पूर्वेषु कामशमी इति कस्यचित्
देशविशेषस्य संज्ञा भवति, अतः अयं समासः भवति। पूर्वशब्दस्य दिग्वाचकस्य इषुकामशमी शब्देन समासः पूर्वेषुकामशमी इति रूपम्, अयं च देशविशेषस्य संज्ञा इत्युक्तं। सप्त च ते ऋषयः सप्त ऋषयः, सप्तन् इति संख्यावाचकस्य ऋषिशब्देन सह समासो भवति। सप्तन् जस् ऋषि जस् इत्यवस्थायां दिक्संख्ये संज्ञायाम् इति सूत्रेण समासे समासः प्रायसंज्ञा सुब्लुकि नलोपप्रातिपदिकान्ति सूत्रेण नकारस्य लोपे सप्त ऋषय इति जाते। ऋत्यकः इति सूत्रेण पाक्षिके प्रकृतिभावे कृते सप्त ऋषयः इति रूपं, समासे कृते तावत् तत्र आद्गुण सूत्रेण गुणे सप्त ऋषि इति जाते। विशिष्टात् जस् प्रत्यये कृते अनुबन्धलोपे ततः परं जसि च सूत्रेण गुणे अयादेशे रुत्वे विसर्गे च सप्त ऋषयः इति रूपं सिद्ध्यति। अत्रि भृगुप्रभृतीनां ऋषीणाम् इयं संज्ञा भवति, अतः संज्ञायामेव इति नियमात् नेह उत्तराः वृक्षाः पञ्च ब्राह्मणाः इत्यादीनि अत्र लक्ष्याणि न सिद्ध्यन्ति। पूर्वेषु कामशमी सप्त ऋषयः इत्युदाहरणम् अनेन सूत्रेण सिद्ध्यति। ततः परं सूत्रं वर्तते तद्वितार्थोत्तरपदसमाहारे च इति। इदमपि अत्यन्तं मुख्यं सूत्रं वर्तते समानाधिकरण तत्पुरुषसमासप्रकरणे। सुप्सुपा इत्यनुवर्तते, दिक्संख्ये इत्यनुवर्तते, प्रत्ययग्रहणे तदन्तग्रहणम्, अतः सुबन्तं सुबन्तेन इत्यर्थः लब्धः। सुबन्तमिति दिक्संख्ये इत्यस्य विशेषणम्, एवं च दिग्वाचकं सुबन्तं संख्यावाचकं सुबन्तं समानाधिकरणेन इत्यनुवर्तते। पूर्वकालैकसर्वजरद् पुराणनवकेवला समानाधिकरणेन इत्यस्मात् सूत्रात् समानाधिकरणेन इत्यनुवर्तते। एवं च दिग्वाचकं सुबन्तं संख्यावाचकं च सुबन्तं समानाधिकरणेन सह समस्यते। कदा? तद्दितार्थोत्तरपदसमाहारे च। तद्दितस्य अर्थः तद्दितार्थः, तद्दितार्थश्च उत्तरपदञ्च समाहारश्च, एतेषां द्वन्द्वः समाहारद्वन्द्वः तद्दितार्थोत्तरपदसमाहारं। तस्मिन् तद्दितार्थोत्तरपदसमाहारे एकापि सप्तमी विषयभेदात् भिद्यते। तथा च श्रूयमाणा सप्तमी विभक्तिः तद्दितार्थे विषयत्वेन उत्तरपदे सामीप्यसम्बन्धेन समाहारे च वाच्यत्वेन अन्वेति। तथा च तद्दितार्थे विषये उत्तरपदे परे समाहारे च वाच्ये दिग्वाचकं सुबन्तं संख्यावाचकं च सुबन्तं समानाधिकरणेन सुबन्तेन सह समस्यते इति सूत्रार्थः सिद्ध्यति। दिग्वाचकस्य समानाधिकरणेन समाहारे समासो न भवति अनभिधानात्। अतः दिग्वाचकस्य उदाहरणं पूर्वस्यां शालायां भवः इति तद्दितार्थे विषये पौर्वशालाः इति रूपं सिद्ध्यति। ततः परम् उत्तरपदे परे पूर्वा शाला प्रिया यस्य सः पूर्वशाला प्रियः, अत्र प्रियशब्दे उत्तरपदे पूर्वा इति दिग्वाचकस्य शब्दस्य शालाशब्देन समासे पूर्वशाला प्रियः इति रूपं सिद्ध्यति। ततः परं संख्यावाचकस्य उदाहरणं तद्दितार्थे विषये षण्णां मातॄणाम् अपत्यं पुमान् शान्मातुरः इति रूपं सिद्ध्यति। ततः परं संख्यावाचकस्य उत्तरपदे परे समासे उदाहरणं पञ्च गावः धनं यस्य, अत्र धनशब्दे उत्तरपरे पञ्चन् शब्दस्य गोशब्देन समासः। अत्र बहुव्रीहि समासे अवान्तरयोः पञ्चन् गोशब्दयोः अवान्तर तत्पुरुषे कृते गोरतद्दितलुकिति सूत्रेण टचि कृते पञ्चगव शब्दे निष्पन्ने तस्य धनशब्देन समासे पञ्चगवधनः इति रूपं सम्पद्यते। तदपरं संख्यावाचकस्य समासे उदाहरणं पञ्चानां गवां समाहारः, अत्रापि गोरतद्दितलुकिति सूत्रेण टच् प्रत्यये कृते सनपुंसकमिति सूत्रेण नपुंसके समाहारद्विगोः नपुंसकत्वेन पञ्चगवम् इति रूपं च सम्पद्यते। एवं च ततः परं सूत्रं वर्तते संख्यापूर्वोधिगुः। एवं च आभ्यां सूत्राभ्याम् अनन्तरम् इदं सूत्रं रचितम्। एवं च दिक्संख्ये संज्ञायाम् इति सूत्रेण ततः परं तद्दितार्थोत्तरपदसमाहारे च इति सूत्रेण यः समासः वीतः तत्र यः संख्यापूर्वकः समासः सः द्विगुः इति कथ्यते इति अस्य सूत्रस्य अर्थः लब्धः। एवं च संज्ञासूत्रमिदं च तद्दितार्थोत्तरपदसमाहारे च इति सूत्रेण विहितः यः समासः संख्यापूर्वकश्च सः द्विगुसंज्ञको भवति। द्विगुश्च इति सूत्रेण तस्य तत्पुरुषसंज्ञा च समुच्चीयते। एवं च शान्मातुरः पञ्चगवदनः पञ्चगवम् इत्येतेषाम् उदाहरणानां द्विगुसंज्ञा सिद्ध्यति। ततः परं सूत्रं वर्तते कुत्सितानि कुत्सनैः। सुबामन्त्रिते पराङ्गवत्स्वर इत्यस्मात् सूत्रात् सुब इत्यनुवर्तते, सः सुपा इत्यस्मात् सूत्रात् सुपा इत्यनुवर्तते। समानाधिकरणेन इति पदं च अनुवृत्तं। सुप्सुपा इति प्रत्ययग्रहणात् तदन्तग्रहणं सुबन्तं सुबन्तेन सह समस्यते इत्यर्थः लब्धः। एवं च कुत्सितानि सुबन्तानि कुत्सनैः समानाधिकरणैः सुबन्तैः सह समस्यते इत्यर्थः सञ्जातः। कुत्सितानि कुत्सा अस्य सञ्जाता इति कुत्सितं, यस्य कुत्सा निन्दा सञ्जाता तत्कुत्सितम् इत्यर्थः, निन्दितम् इति तात्पर्यं, निन्दाविषयभूतम् इत्यर्थः। एवं च तादृशं कुत्सितं सुबन्तं कुत्सनैः कुत्सायां करणभूतेन सुबन्तेन सह समस्यते इत्यर्थः लब्धः। तथा च कुत्स्यमानानि सुबन्तानि कुत्सनैः सुबन्तैः सह समस्यन्ते इत्यर्थः सम्पद्यते। वैयाकरणश्चासौ खसूचिश्च वैयाकरणखसूचिः, मीमांसकश्चासौ दुर्दुरूटः मीमांसकदुर्दुरूटः इत्युदाहरणानि सम्पद्यन्ते। विशेषणं विशेषेण बहुलमित्यनेन समासे तु विशेषणस्य पूर्वनिपातः स्यात्,
तद्वारणाय सूत्रमिदम् आरब्धम्। अथ विषयसङ्ग्रहः। अस्मिन् पाठे तत्पुरुषसमासमधिकृत्य पाणिनिना 50 सूत्राणि तत्पुरुषसमासविधानार्थं रचितानि। द्वितीयाध्यायस्य प्रथमे पादे 22 सूत्रमस्ति तत्पुरुषः इति। इदम् अधिकारसूत्रं च भवति, संज्ञासूत्रं च भवति। सर्वेषाम् अधिकारसूत्राणाम् अधिकारस्य अवधिः वर्तते एव। इदं च तत्पुरुषः इति सूत्रं शेषो बहुव्रीहि इति सूत्रात् पूर्वपर्यन्तम् अधिक्रियते। तथा च तावत्पर्यन्तं यानि सूत्राणि सन्ति तैः सूत्रैः विधीयमानानां समासानां तत्पुरुषः इति संज्ञा। तत्र मध्ये दिक्सङ्ख्ये संज्ञायां तद्दितार्थो द्रवदसमाहारे च इति सूत्रद्वयं वर्तते। आभ्यां सूत्राभ्यां विहितस्य समासस्य संख्यापूर्वो दिगुः इत्यनेन सूत्रेण द्विगुसंज्ञा, ततः परं द्विगुसंज्ञायां लब्धायां द्विगुश्च इति सूत्रेण तत्पुरुषसंज्ञा च भवति। तत्रैव तत्पुरुषसमानाधिकरणकर्मधारयः इत्यपि वर्तते। अतः कर्मधारयसंज्ञापि तत्पुरुषस्य कश्चन अवान्तरभेदः एव। अतः द्विगुः कर्मधारयः एतदपि तत्पुरुषस्य अवान्तरभेदः इति मन्तव्यः। नमो नमः।